श्रीगणेशाय नमः। स्तोत्रनिधि श्रीशिवस्तोत्राणि श्रीरुद्रकवचम्। ॐ अस्य श्रीरुद्रकवचस्तोत्रमहामन्त्रस्य दुर्वासर्षिः अनुष्टुप्छन्दः त्र्यम्बकरुद्रो देवता रहां बीजं श्रीं शक्तिः ह्रीं कीलकं। मम मनसोऽभीष्टसिद्ध्यर्थे जपे विनियोगा ह्रामित्यादि षडिञ्जेः षडन्यासा ध्यानं शान्तं पद्मासनस्थशशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं चक्रं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टा प्रलयोतवहं साकुशं वामभागे नानालङ्कारयुक्तस्फटिकमणिनिभ पार्वतीशं नमामि। दुर्वास उवाच प्रणम्या शिरसा देवं स्वयंभू परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुं। रुद्रवर्मा प्रवक्ष्यामि अङ्गप्राणस्य रक्षये अहोरात्रमयं देवं रक्षार्थनिर्मितं पुरा। रुद्रो मे जागृतः पातु पातु पार्श्वहरस्तथा शिरो मे ईश्वरा पातु ललाटं नीललोहिता नेत्रयोत्र्यम्बका पातु मुखं पातु महेश्वरा कर्णयोः पातु मे शम्भो नासिकायां सदाशिवा वशिगा पातु मे जिह्वा ओष्ठो पातु अम्बिकापति श्रीकण्ठा पातु मे ग्रीवा बाहु चैव पिनाकधृत हृदयं मे महादेव ईश्वरो व्यातस्तनान्तरं नाभिकटिं च वक्षश्च पातु सर्व उमापतिः बाहु मध्यान्तरं चैव सूक्ष्मरूप सदाशिव स्वरं रक्षतु सर्वेषु गात्रनीचं यथाक्रमं वज्रशक्तिधरं चैव पाशाङ्कुशं धरं तथा गण्डशूलधरं नित्यं रक्षतो त्रिदशेश्वरः। प्रस्थानेषु पदे चैव वक्षमूले नदीतटे सन्ध्यया राजभवने विरूपाक्षस्तु पातु मां शीतोष्णदकालेषु तोहीनद्रुमकण्टके निर्मनुष्ये समे मार्गे त्राहि मां वृषभध्वज। इतेन्द्ररुद्रकवचं पवित्रपापनाशनं महादेवप्रसादेन दुर्वासो मुनिकल्पितं। ममाख्यातं समासेन न भयं विन्दति क्वचित् प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनं। विद्यार्थी लभते विद्या धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयं विन्दते क्वचित्। अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नुयात्। त्राहि त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि मां त्रिपुरान्तक। पाशं खड्वाङ्गदिव्यास्त्रं त्रिशूलं रुद्रमेव च। नमस्कारोमि देवेशि त्राहि मां जगदीश्वर। शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैव त्राहि मां भक्तवत्सला। त्वं चित्तं त्वं मानसं च त्वं बुद्धिस्त्वं परायण। कर्मणा मनसा चैवं त्वं बुद्धिश्च यथा सदा। ज्वरभयं छिन्दी सर्वज्वरभयं छिन्दी ग्रहभयं छिन्दी। सर्वशत्रुनिवर्त्यापि सर्वव्याधिनिवारणं रुद्रलोकं सगच्छति रुद्रलोकं सगच्छत्यो नम इति। इति स्कन्दपुराणे दुर्वासप्रोक्तं श्रीरुद्रकवचम्। यह रुद्र कवच आपकी और आपके परिवार की सदा रक्षा करे, इसी कामना के साथ जय श्री हरि नारायण।